ओम मनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु मत्वर्थीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः तत्र सूत्रं पठितं तसौ मत्वर्थे इति। प्रथमाध्यायस्य चतुर्थपादस्य इदं सूत्रं तत्र उक्तं यत् तान्तसान्तौ भसंज्ञौ स्तः मत्वर्थे प्रत्यये परे इति। भसंज्ञा कुतः अपेक्षिता इति चेत् वसोः सम्प्रसारणम् इत्यादीनि भसंज्ञाश्रितानि कार्याणि यथा स्युः तदर्थम्। अतः विदुष्मान् इति रूपम् अस्माभिः साधितम्। तत्र विद्वस् मतुप् इत्यत्र विद्वस् इत्यस्य वसोः सम्प्रसारणम् इत्यनेन विद्वस् इत्यत्र यः वस् इति भागः वर्तते तस्य वकारस्य सम्प्रसारणे सति विदुष्मान् इति रूपं साध्यते। तस्य च रूपसिद्धिः अस्माभिः विस्तरेण तत्र गतपाठे कृतैव। तदनन्तरं तत्र वार्तिकम् अस्माभिः पठितं गुणवचनेभ्यो मतुपोलुगिष्टः इति। नाम गुणवाचकाः सन्ति ये शब्दाः तेभ्यः मतुपः लुक् भवति। मतुप् इति प्रत्ययस्य लुक् इष्यते इति वार्तिकस्य अर्थः पठितः। तत्र शुक्लः गुणः अस्याम् अस्ति इति, शुक्लः गुणः अस्य अस्ति इति शुक्लः पटः इति रूपं साधितं। तद्वत् कृष्णः पटः इति अन्यदपि रूपं तत्र साधितं। ततः अग्रे सूत्रं पठितम् अस्माभिः मादुपदहायाश्च मदोर्वयवादिभ्यः इति। तस्य अर्थः दृष्टः। मवर्ण अवर्णान्तात् मवर्णावरणोपदहाच्च यवादिवर्जितात् परस्य मतोः मस्य वः स्यात्। नाम मतुप् इति प्रत्ययस्य यः मकारः वर्तते तस्य वकारादेशः भवति इति तस्य अर्थः दृष्टः। ततः तत्र क्रमशः किंवान् ज्ञानवान् विद्यावान् लक्ष्मीवान् यशस्वान् भास्वान् इत्यादीनि उदाहरणानि दृष्टानि। प्रत्युदाहरणानि तु तत्र यवमान् भूमिमान् इति द्वयं दृष्टं, प्रत्युदाहरणद्वयं दृष्टं। नाम यवादिगणे पठितत्वात् अत्र मकारस्य नाम मतुपः मकारस्य यकारः न भवति इति भावः। भूमि इत्यत्र तु मकारोपधत्वात् मकारस्य नाम मतुपः मकारस्य वत्वं प्राप्तमासीत्। ततः अस्माभिः अग्रिमं सूत्रं तत्र पठितं झयः इति। तत्र अस्य सूत्रस्य अर्थः दृष्टः यत् झयन्तात् मतोः मस्य वः स्यात् इति। ततः तत्र विद्युत्वान् इति रूपं साधितम् अस्माभिः। अपदान्तत्वान् जष्ट्वम् इति तत्र पठितम्। अतः विद्युत्वान् इति नाम तत्रापि पदान्तत्वं कुतः न भवति चेत् तसौ मत्वर्थे इत्यनेन भसंज्ञा भवति। भसंज्ञा च पदसंज्ञायाः बाधिका भवति इति तत्र तकारः तथैव तिष्ठति।
तस्य जष्ट्वेन दकारः न भवति, विद्युद्वान् इति न भवति, विद्युद्वान् इति न भवति, परन्तु विद्युत्वान् इत्येव भवति। तदनन्तरं संज्ञायाम् इति सूत्रम् अस्माभिः पठितम्। संज्ञायां गम्यमानायामपि मतोः मस्य वः स्यात् इति तस्य अर्थः दृष्टः। अहीवती मुनीवती इति रूपद्वयं साधितम्। नदीविशेषस्य संज्ञा इदं भवति, अतः तत्र उक्तं शरादित्वात् दीर्घः। तत्र शरादीनाञ्च इति सूत्रं पूर्वम् अस्माभिः पठितं वर्तते, तेन अत्र दीर्घः भवति इति मूलग्रन्थकारेण स्मारितं। समीचीनं। तदनन्तरं सूत्रम् अस्माभिः पठितम्। आसन्दीवत् ष्ठीवत् चक्रीवत् कक्षीवत् द्रुमण्वत् चर्मण्वती इति। अस्य सूत्रस्य पदच्छेदः अर्थः च दृष्टः। तत्रोक्तं निपात्यन्ते इति, नाम एतेषां निपातनं क्रियते इति। ततः एवम् उदाहरणानि तु द्रष्टव्यानि वर्तन्ते। नाम के शब्दाः अत्र निपात्यन्ते, तेषु च किं किं निपात्यते। मूले उक्तं खलु एते 6 संज्ञायां निपात्यन्ते, नाम संज्ञायां गम्यमानायाम् एते 6 शब्दाः निपात्यन्ते इति। तत्र अग्रे एतावान् विशेषः अस्माभिः गतपाठे पठितः, अग्रे पठनीयम् अस्ति। गतपाठस्य अन्ते व्याख्यायां तदेव इमाः पङ्क्तयः पठिताः। संज्ञायाम् अहीवति इत्यादि नदीविशेषस्य, नगरीविशेषस्य वा संज्ञा शरादित्वादिति, शरादीनाञ्च इति दीर्घ इत्यर्थः। आसन्दीवत् समाहारे ह्रस्वत्वं निपात्यन्ते इति एतावान् भागः पठितः। समाहारद्वन्द्वे ह्रस्वत्वम् इति तु व्याख्यातुः वचनं न युज्यते, अथवा तस्य पुरतः तादृशः पाठः आसीत् येन अन्ते चर्मण्वति इति श्रूयमाणं स्यात्। तत्पुरस्कृत्य वा ग्रन्थकारः तथा वदन्नस्ति, परन्तु अस्माकं पुरतः तु अस्य सूत्रस्य अन्ते दीर्घः एव वर्णः वर्तते, अतः ह्रस्वत्वम् अत्र न युज्यते इति अस्माभिः गतपाठे प्रतिपादितम्। एतावान् भागः अस्माभिः गतपाठे पठितः। अयञ्च भागः तत्र मत्वर्थीयप्रकरणस्य 9मः पाठः सम्पन्नः। अधुना तावत् मत्वर्थीयप्रकरणस्य अस्य 10मः पाठः अस्माकं क्रमे तत्र आरब्धः भवति। तत्र 10मे अस्मिन् पाठे अग्रे पश्यामः। व्याख्याता किं कथयति आसन्दीभावादिकमेव अत्र निपात्यते, वत्त्वं तु संज्ञायाम् इति सिद्धम् इति। नाम तत्र आसन्दी इत्यादयः आदेशाः एव अत्र केषाञ्चन शब्दानां स्थाने निपात्यन्ते। अत्र यः मतुप् श्रूयते निपातितेषु शब्देषु, तेषां वकारादेशस्तु गतसूत्रं यद् वर्तते संज्ञायां तेन एव सिद्धः भवति इति भावः। समीचीनम्। अस्तु, मूले किम् उक्तं पश्यामः। आसनशब्दस्य आसन्दीभावः इति। एवं खलु, तत्र आसनम् अस्यास्ति इति विग्रहे आसनशब्दात् प्रथमान्तात् मतुप् प्रत्ययः भवति, तदस्यास्त्यस्मिन् इति मतुप् इति। तस्य आसन इति एतस्य शब्दस्य स्थाने आसन्दीवदष्ठीवत् चक्रीवत् इत्यनेन सूत्रेण आसन्दी इति
एषः भावः निपात्यते, नाम एषः आदेशः निपात्यते। एवं खलु। तर्हि आसन्दी मत्, मकारस्य वकारः भवति आसन्दीवत्। आसन्दीवत् शब्दः मूलशब्दः अत्र सिद्धः भवति। अयं ग्रामः तत्र उदाहृतं मूले किल, आसन्दीवान् ग्रामः इति। अयं ग्रामः आसन्दीवान् वर्तते, नाम आसनानि अत्र वर्तन्ते अथवा आसनानि अस्य वर्तन्ते इति भावः, इति अर्थः। समीचीनम्। अन्यत्र आसनवान्, तत्र ग्रामश्चेत् आसन्दीवान्, अन्यः चेत् तर्हि सः आसनवान् इति भवति इति तत्र ग्रन्थकारेण उच्यमानं वर्तते। अन्यथा आसनवान् इत्येव तत्र प्रयोगः भवति इति। ततश्च अग्रे उक्तम् अस्थिशब्दस्य अष्ठीभावः निपात्यते। अस्थि यः शब्दः तस्य स्थाने अष्ठी इति आदेशः निपात्यते। तर्हि कथं विग्रहः अत्र, अस्थीनि अस्य सन्ति इति विग्रहः। वस्तुतः गत उदाहरणं यद्दृष्टम् अस्माभिः, किम् आसन्दीवान् ग्रामः इति, तत्र ग्रामः आसन्दीवान् अपि भवति आसनवान् अपि भवति इति तत्र वक्तव्यम्। ग्रामार्थे एव आसन्दीवान् भवति इति एतावता तादृशं विवरणं न पठितं वर्तते। आम्, एतावदुक्तम् अन्यत्र आसनवान्, नाम अन्यत्र नाम क्व, असंज्ञायाम् इत्यर्थः। संज्ञायां गम्यमानायामेव एते निपात्यन्ते, नाम कस्यचित् ग्रामस्य संज्ञा स्यात् आसन्दीवान् इति, अतः संज्ञा चेत् गम्यमाना अस्ति तदा एव एतेषां निपातनं भवति। संज्ञा यदि न गम्यमाना भवति तदा तु एतेषां निपातनं न इति भावः। समीचीनम्। एवं खलु। अग्रे तदेव अष्ठीवान् इति रूपम्, अस्थीनि अस्य वर्तन्ते अथवा अस्थीनि अस्य सन्ति, अस्थीनि अस्मिन् सन्ति इति एतादृशः कश्चन ग्रामो वा अथवा यः कोऽपि वा तत्र संज्ञा गम्यमाना भवेत् परन्तु, एवं किल। अतः तदेव अस्थि इत्यस्मात् मतुपि अस्थि इत्यस्य स्थाने अष्ठी शब्दस्य निपातनं क्रियते। अतः अष्ठीवान्, मतुपः मकारस्य वत्वं तु गतसूत्रेण एव सिद्धं भवति। अष्ठीवत शब्दस्य विभक्तिकार्यं कृत्वा पुल्लिङ्गे अष्ठीवान् इति रूपं सिद्धं भवति। संज्ञा यदि नास्ति तर्हि तु अस्थीनि अस्मिन् सन्ति अथवा अस्य वर्तन्ते इति अर्थे अस्थिमान् इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। अग्रे कथयति चक्रशब्दस्य चक्रीभावः, चक्रीवान् नाम राजा इति। कश्चन राजा, तस्य नाम चक्रीवान् इति वर्तते। अतः अत्रापि चक्रशब्दात् मतुपि सति चक्रशब्दस्य चक्री इति दीर्घ ईकारान्तः आदेशः निपात्यते। समीचीनं। कस्यचित् राज्ञः नाम चक्रीवान्, यदि नाम नास्ति संज्ञा नास्ति तदा तु चक्र इति तथैव तिष्ठति, तत्र चक्रवान् इति रूपं भवति। चक्रवान् अन्यत्र इत्युक्तं। समीचीनं। ततः कक्ष्यायाः सम्प्रसारणम् इति अग्रे उच्यते। व्याख्याता अपि कथयति कक्ष्यायाः सम्प्रसारणं निपात्यते इति शेषः, नाम तस्य सम्प्रसारणस्यापि निपातनं क्रियते इति भावः। समीचीनम्।
तर्हि तत्र अग्रे किं रूपम् अस्ति? कक्षीवान् नाम ऋषिः, कश्चन ऋषिः, तस्य नाम कक्षीवान् वर्तते। तर्हि कक्ष्या इति शब्दात् मतुपि कक्ष्या इत्यस्य सम्प्रसारणम् अपि निपात्यते, सम्प्रसारणमेव निपात्यते वस्तुतः। तर्हि कक्ष्या इत्यत्र यः यकारः वर्तते तस्य स्थाने ईकारः सम्प्रसारणवर्णः भवति। समीचीनं। ततः सम्प्रसारणाच्च इत्यनेन पूर्वरूपं भवति। समीचीनं। कक्षि वत् मत्, मतुपः मत् अवशिष्यते खलु, ततः तस्य इकारस्य दीर्घः भवति। एवं खलु, निपातनेन दीर्घे सति कक्षीवत् इति शब्दः सिद्धः भवति। वस्तुतः सम्प्रसारणं पृथक् यद् वक्तुम् आपतितं तत्र स्वारस्यं किमपि स्यादेव, अन्यथा निपातनवशादेव कक्ष्या इत्यस्य स्थाने कक्षी इति निपातनं कर्तुं, साक्षादेव निपातनं कर्तुं शक्यते खलु। सम्प्रसारणस्य निपातनं कृत्वा ततः प्रक्रिया वक्तव्या इत्यत्र किमपि स्वारस्यं स्याद् वा? निश्चयेन स्यादेव, मूले तु सद्यः नोक्तम्। एवं खलु। तर्हि कश्चन ऋषिः कक्षीवान् इति संज्ञा अस्ति। संज्ञात्वं यदि नास्ति तर्हि तु कक्ष्या अस्य अस्ति इति कक्ष्यावान् इत्येव भवति। व्याख्याता कथयति, न सम्प्रसारणे इति सूत्रभाष्ये, न सम्प्रसारणे सम्प्रसारणम् इति सूत्रभाष्ये, इति सूत्रभाष्ये तु कक्ष्यायाः पाठः अनार्षः इत्याहुः। नाम अत्र कक्ष्या इति पाठः यः, कक्ष्या इत्यस्य शब्दस्य पाठः अनार्षः वर्तते। कक्ष्या इत्यस्य स्थाने कक्षीभावः न भवति इति विषयस्य अनार्षत्वं वा, अथवा कक्षीवत् इति शब्दः एव अत्र अनार्षत्वं भजते वा इति भाष्ये कश्चन विषयः तत्र उक्तः वर्तते। समीचीनं। विस्तरेण परिज्ञानाय तु न सम्प्रसारणे सम्प्रसारणमिति सूत्रगतं भाष्यमेव अस्माभिः सकृत् द्रष्टव्यं स्यात्। भवतु। ततः अग्रे पश्यन्तु। लवणशब्दस्य रुमण् भावः। रुमण्वान् नाम पर्वतः। कश्चन पर्वतः, तस्य नाम किं? रुमण्वान्। तर्हि कथं विग्रहः तत्र? लवणम् अस्मिन् वर्तते अथवा लवणम् अस्य वर्तते। अस्मिन् अर्थे लवणशब्दात् मतुप्। एवं खलु। लवण इत्यस्य स्थाने रुमण् इति आदेशः निपात्यते। रुमण् मत् संज्ञायाम् इत्यनेन मतुपः मकारस्य वत्वं रुमण्वत् इति शब्दः सिद्धः भवति। रुमण्वत् इति शब्दस्य प्रथमाविभक्तेः एकवचने विभक्तिकार्यादिकं कृत्वा रुमण्वान् इति रूपं सिद्धं भवति। समुज्ञायाम्। समुज्ञात्वं यदि नास्ति तर्हि तु लवणशब्दः तथैव तिष्ठति। लवणम् अस्य वर्तते अथवा अस्मिन् वर्तते इत्यस्मिन् अर्थे लवणवान् इति रूपं तत्र भवति। समीचीनं। ततः अग्रे तत्र उक्तं चर्मणः नलोपाभावः णत्वञ्च इति। चर्मन् इति यः शब्दः वर्तते, अग्रिमशब्दविषये उच्यते अधुना, तस्य नकारस्य लोपस्य अभावः णत्वञ्च निपात्यते। चर्म अस्यां वर्तते, अस्मिन् अस्याः वा वर्तते इति एतादृशी नदी चर्मण्वती नदी भवति। तत्र चर्मन् शब्दात् मतुपि मतुपि सति तत्र चर्मन् इत्यस्य नकारस्य लोपः न भवति, णत्वञ्च भवति। एवं खलु। अतः णत्वस्य निपातनस्य अपेक्षा नास्ति। अट्कुवाङ्मम् इत्यनेनापि णत्वं तु भवितुम् अर्हति।
एवं सत्यं सत्यं न भवितुमर्हति। कुतः? यतः पदान्ते एषः नकारः भवति। मतुपि परतः पदान्तत्वं भवति। चर्मन् इत्यस्य पदान्तत्वं भवति यदि, तर्हि पदान्तस्य इति निषेधः प्रवर्तते। यः णत्वनिषेधः रामान् इत्यादिषु अस्माभिः पठितः। अतः णत्वमपि अत्र अपेक्षितम् इति कृत्वा निपातनवशात् अत्र णत्वमपि निपात्यते। चर्मण्वती नाम नदी, यत्र तु संज्ञा नास्ति तत्र तु चर्मवती इत्येव रूपं भवति। चर्मवती इत्यन्यत्र, अन्यत्र अर्थात् असंज्ञायाम् इति भावः। समीचीनम्। इति एतावान् विशेषः आसन्दीवदष्ठीव चक्रिवद् इत्यादि सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे च सूत्रम् अत्र वर्तते एवम्। तत्र कथयति उदन्वानुदधौ च इत्यस्ति अग्रिमं सूत्रम्। समीचीनं। सूत्रे उदन्वान् इति एकं पदं भवति, प्रथमान्तं भवति। उदधौ इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। समीचीनम्। ततः अत्र सूत्रार्थः ज्ञातव्यः। संज्ञायाम् इति अनुवर्तते अत्र। अयमपि विषयः अष्टमाध्यायस्थः एव वर्तते। समीचीनं। मादुपदः याश्च मतोरवयवादिभ्यः इत्यतः आरभ्य अष्टमाध्यायस्थानि इमानि सूत्राणि अस्माभिः पठ्यमानानि वर्तन्ते। तदपि स्मर्तव्यम्। येषु मतुपः सम्बन्धः वर्तते इति कृत्वा इमानि अत्र प्रकरणे पठितानि। समीचीनं। कथयति सूत्रार्थः द्रष्टव्यः। उदधौ संज्ञायां चेत् इति व्याख्याता इङ्गितं करोति। पश्यामः मूले किमुक्तं। कथयति उदकस्य उदन् भावः मतौ उदधौ संज्ञायां च। नाम उदकशब्दस्य उदन् इति आदेशः भवति कदा मतुप्रत्ययः यदा परतः भवति तदा उदधौ नाम समुद्रार्थे गम्यमाने संज्ञायाञ्च गम्यमाने इति भावः। अर्थद्वयम् अत्र अपेक्षितं। समुद्रार्थः संज्ञार्थश्च। एवं खलु। तर्हि तत्र पश्यन्तु, समुद्रस्य पर्यायवाची शब्दः एषः विशेषः अत्र वर्तते। उदकम् अस्य अस्ति अथवा उदकम् अस्मिन् अस्ति। उदकं नाम जलं, तत् समुद्रे एव खलु भवति। समीचीनम्। इत्यस्मिन् अर्थे मतुप्रत्ययः भवति। मतुपि परतः उदकशब्दस्य स्थाने उदन् इति आदेशः क्रियते। उदन् मत्। समीचीनम्। अकारोपधः अस्य वर्तते इति कृत्वा मादुपदः याश्च मतोरवयवादिभ्यः इत्यनेन मकारस्य वत्वं भवति। उदन्वत् विभक्तिकार्यं कृत्वा उदन्वान् इति प्रथमाविभक्तेः एकवचने रूपं भवति। उदन्वान्, उदन्वन्तु, उदन्वन्तः, उदन्वन्तम्, उदन्वन्तौ, उदन्वतः, उदन्वता, उदन्वते, उदन्वतः, उदन्वतः, उदन्वति। एवं रीत्या रूपाणि अत्र अवगन्तव्यानि। उदध्यर्थे अपि उदन्वान् इति प्रयुज्यते। कश्चन ऋषिः अपि वर्तते, तस्य संज्ञा नाम भवति किम्, उदन्वान् इति। अतः तस्मिन् अर्थे अपि अस्य प्रयोगः अर्हति भवितुम्। समीचीनम्। अग्रे व्याख्याता किञ्चित् कथयति। वस्तुतस्तु उदन्वाश्च इत्येव सूत्रयितुम् उचितम्। संज्ञायाम् इत्यनुवृत्त्या एव समुद्रे अपि उदन्वच्छब्दस्य सिद्धत्वात् इति भाष्ये स्याद्वा न वा इति द्रष्टव्यम्।
तथापि युक्तिः सम्यगेव अस्ति इति भाति। उदन्वांश्च संज्ञायाम् उदन्वान् इति शब्दः भवति। पुनः च ग्रहणसामर्थ्यात् ऋष्यर्थे अपि भवति इति अर्थः। अत्र उदन्वांश्च इति सूत्रम् एतावदेव सूत्रं कृत्वा अर्थः अभीष्टः वक्तुं शक्यः, परन्तु सूत्रकारेण उदन्वान् उदधौ च इत्युक्तं, स्पष्टतया उक्तं। समीचीनम्। अस्मिन् सूत्रे एतावान् विशेषः भवति। अग्रे सूत्रं वर्तते राजन्वान् सौराज्ये इति। समीचीनं। सूत्रे द्वे पदे स्तः। राजन्वान् इति एकं पदं भवति। पदमिदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सौराज्ये इति द्वितीयं पदं भवति, सप्तम्यन्तमिदं पदं भवति। सौराज्य इत्यस्य सप्तम्याः एकवचनम् इदं भवति। समीचीनम्। प्रकृते संज्ञायाम् इत्यनुवर्तते। अग्रिममेव सूत्रं भवति। 13, 12, 11, 10, 9 च सूत्रं वयं क्रमशः पठितवन्तः इतः पूर्वम् अस्य 8माध्यायस्य द्वितीयपादस्य। इदं 14 सूत्रं भवति। अत्र कः सूत्रस्य अर्थः इति चेत्, नाम सौराज्ये अर्थे गम्यमाने राजन्वान् शब्दः निपात्यते इति भावः। शोभनैः राजभिः युक्तः यः सः राजन्वान् भवति इति। तदेव व्याख्यातारं पश्यामः। सुशोभनः राजा यस्य देशस्य, अथवा बहुवचनान्ततया अपि विगृहीतुं शक्यते, यस्य देशस्य सः सुराजा। समीचीनं। तस्य भावः सौराज्यं। सुराजा यः अस्ति तस्य भावः सौराज्यं। भावार्थे तत्र श्ञै वक्तव्यः। तस्मिन्, इदानीं सूत्रार्थं कथयन्नस्ति, तस्मिन् नाम सौराज्यार्थे राजन् शब्दात् मतुपि मादुपधायाश्च इति वत्वं सिद्धं। नाम वत्वं मतुपः मकारस्य वकारादेशस्तु मादुपधायाश्च इत्यनेन एव सिद्धः भवति। नलोपाभावोऽत्र निपात्यते, नाम नलोपस्य अभावः अत्र निपात्यते इति भावः। समीचीनम्। अग्रे कथयति, तावदेव अत्र राजन्वान् इति सिद्ध्यति तावदेव, परन्तु उदाहृतं वर्तते तत्र किम्, राजन्वती भूः इति। वस्तुतः सूत्रे तु राजन्वान् इति पुंसि दृश्यते, परन्तु उदाहरणं पुल्लिङ्गे प्रदत्तं वर्तते। पुल्लिङ्गे अपि उदाहरणं स्यात्। कालिदासस्य उदाहरणमिदं प्रदत्तं वर्तते। राजन्वती भूः, तत्र रघुवंशे 6 सर्गस्य 22 श्लोकः भवति। कामं नृपाः सन्तु सहस्रशोऽन्ये राजन्वतीम् आहुरनेन भूमिं नक्षत्रताराग्रहसङ्कुलापे ज्योतिष्मतिचन्द्रमसैव रात्रिः इति। रघुवंशस्य श्लोकः सम्पादकेन तत्र पादटिप्पण्यां दत्तः वर्तते मम पुस्तके। अतः तत्रत्यम् उदाहरणं कालिदासस्य इदमत्र उदाहृतं वर्तते। वस्तुतः राजन्वान् इति निष्पन्नं पदमेव सूत्रे पठितं,
तत्र विद्यमानं यत् प्रातिपदिकं तत् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमादाय स्त्रीलिङ्गस्य उदाहरणमत्र प्रदत्तं वर्तते। परन्तु लिङ्गविशिष्टपरिभाषा तदा प्रवर्तेत यदि राजन्वान् इति न पठित्वा राजन्वत् इति प्रातिपदिकं यदि पठितं स्यात्। राजन्वान् इति पुल्लिङ्गस्थम् उदाहरणं तत्र पठितमिति कृत्वा कथं स्त्रीलिङ्गे विद्यमानम् उदाहरणम् अत्र प्रदत्तम् इति द्रष्टव्यम्। कदाचित् युक्त्या प्रतिपाद्येत स्त्रीलिङ्गे अपि अत्र उदाहरणम्। अतः उद्ग्रन्थाः अत्र अस्मिन् विचारे द्रष्टुं शक्याः। काशिकाकारं पश्यामः। सः अत्र सत्यं ददाति, स्त्रीलिङ्गे अपि उदाहरति। शोभनः राजा यस्मिन्निति सः राजन्वान् देशः राजन्वती पृथ्वी इति कथयति। तदेव अत्र प्रातिपदिकगतं यत् प्रातिपदिकं तत् प्रातिपदिकमादाय एव लिङ्गविशिष्टस्यापि अत्र ग्रहणं कर्तव्यं स्यात्। न्यासकारः तत्र लिखति राजन्वान् इति पुल्लिङ्गं तस्य अतन्त्रतां दर्शयितुं राजन्वती पृथ्वी इति उदाहरणोपन्यासः इति न्यासकारः कथयति, जिनेन्द्रबुद्धिमहोदयः, काशिकायाः व्याख्याता। नाम पुल्लिङ्गनिर्देशः अत्र अतन्त्रः वर्तते, अप्रधानः वर्तते। तेन पुल्लिङ्गे एव अयं प्रयोगः भवति इति नास्ति। तस्यैव अनुकरणं कुर्वता वस्तुतः काशिकाकारस्य अनुकरणं कुर्वता भट्टोजिदीक्षितेन अत्र राजन्वती इति प्रयोगः कालिदासस्य अत्र उक्तः। यद्यपि काशिकायामेव अस्ति राजन्वती भूः, समीचीनम्। अग्रे प्रत्युदाहरणं तत्र उक्तं राजवान् अन्यत्र। राजवान् इत्युदाहरणं तु अन्यत्र, नाम संज्ञा यत्र न भवति तत्र राजवान् इति सिद्ध्यति अथवा राजवती इति सिद्ध्यति। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। एतावत् अत्र पठित्वा ततः पुनः तद्धितप्रकरणं प्रति आगच्छति ग्रन्थकारः। नाम अष्टमाध्यायात् पुनः पञ्चमं प्रविशति इति अग्रे सूत्रम् अस्ति। तत्र व्याख्यातुत्रा गतसूत्रे यदुक्तं तत्सर्वम् अस्माभिः पठितं किल। तस्मिन्नर्थे राजन्वान् शब्दे मदपि मादुबधायाः इति वक्तुं सिद्धं न लोपाभावः निपात्यते। सत्यं पठितं। नाम संज्ञायां न लोपः प्रातिपदिकान्तस्य इत्यनेन प्राप्तः आसीत्, परन्तु तस्य अभावः तत्र निपात्यते इति भावः। समीचीनं। ततः तत्र अग्रे सूत्रं वर्तते पञ्चमाध्यायस्थं प्राणिस्थादातो लजन्यतरस्याम् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। प्राणिस्थं नाम प्राणिषु तिष्ठति यत् तत् प्राणिस्थं भवति। तस्मात् प्राणिस्थात् उपपदसमासः अत्र वर्तते। सुपिस्थः इत्यनेन कप्रत्ययान्तः एषः शब्दः भवति। पञ्चम्यन्तं प्राणिस्थात्। आतः इति अपि पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। लच् अग्रिमः प्रत्ययः, अग्रिमं पदम् अत्र भवति। लच् अत्र प्रत्ययः भवति। अन्यतरस्याम् इति विकल्पार्थे उपयुज्यते। विभक्तिप्रतिरूपकम् अव्ययं विकल्पार्थे उपयुज्यते। प्रकृते तदस्यास्त्यस्मिन् इति मतुपित्यस्मात् सूत्रात् तद् इत्यनुवर्तते।
नैव तदस्यास्ति अस्मिन् नाम मतुवर्जं सर्वमपि सूत्रमत्र अनुवर्तते। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा तद्धिताः एते अन्ये च अधिकाराः अत्र लभ्यन्ते। ततः तत्र सूत्रार्थः उच्यते। व्याख्यात्र पश्यन्तु, मूले तु उदाहरणमेव साक्षात् दत्तं। कः सूत्रार्थः? आदन्तात् प्राणिस्थवाचिनः, प्राणिषु भवति यत्, प्राणिनि तिष्ठति यत्, तद्वाचकः शब्दः अपेक्षितः। तत्रापि कीदृशः? आदन्तः अर्थात् आकारान्तः, दीर्घाकारान्तः एव शब्दः अपेक्षितः। तादृशात् शब्दात् मत्वर्थे लज् वा स्यात् इत्यर्थः। नाम मत्वर्थे लच् इति प्रत्ययः भवति इति सूत्रस्य अस्य अर्थः भवति। समीचीनम्। ततः अत्र उदाह्रियते। चूडालः, चूडावान्, लचः पक्षे चूडालः। कथं विग्रहः? चूडा अस्य अस्ति अथवा चूडा अस्मिन् अस्ति इत्यस्मिन् अर्थे चूडाशब्दात् मतुबर्थकः लच् इति प्रत्ययः भवति। चूडा ल, लचः ल अवशिष्यते, चकारस्य इतसंज्ञा भवति, चित्करणस्य स्वरे प्रयोजनं भवति। चूडालः इति रूपं सिद्धं भवति। पक्षे मतुः भवति, अतः तत्र चूडावान् इति भवति। मतुपः मकारस्य मादुपधायाश्च मतोर्वोयवादिभ्यः इत्यनेन वत्वं भवति। चूडावत् इति शब्दः भवति, पुल्लिङ्गे विभक्तिकार्यं कृत्वा चूडावान् इति रूपं सिद्धं भवति। स्त्रीलिङ्गे तु तावत् चूडावती इत्यपि प्रयोगः अत्र कर्तुं शक्यः। समीचीनम्। ततः तत्र प्रत्युदाह्रियते। प्राणिस्थात् इति किम्? चूडा इत्यस्य अर्थः ज्ञायते किल? शिखा। अग्रे उच्यते प्राणिस्थात् इति किम्? शिखावान् दीपः। एवं खलु? अत्र नाम दीपस्य प्रकाशाकृतिविशेषः अपि शिखा इति शब्देन उच्यते। परन्तु दीपः न प्राणी, तस्मिन् तु प्राणाः न सन्ति खलु। अतः तत्र लच् न भवति, परन्तु मधुवेव भवति। मतुपि सति शिखावान् वत्वं भवति मकारस्य प्राणि मादुपधायाश्च इत्यनेन, अतः शिखावान् इत्येव प्रयोगः भवति। शिखालः दीपः इति वक्तुं न शक्नुमः, अथवा शिखावलः दीपः। तत्र शिखाशब्दात् वलच् इति अग्रे वक्ष्यते, लच् न भवति, वलच् इति वक्ष्यते अग्रे। परन्तु तत्र प्रकृते तु सः अपि न भवति। कुतः? यतः दीपः यः वर्तते सः प्राणी नास्ति, अप्राणी वर्तते, अतः तत्र तु मधुवेव भवति इति भावः। व्याख्याता तत्र कथयति शिखावान् दीप इति कथयति। अत्र शिखाशब्दस्य दीपाग्रवाचिनः प्राणिस्थवाचित्वाभावात् न लज् इति भावः, नाम लच् न भवति इति भावः। ततः अग्रे कथयति। अग्रे अत्र कश्चन विशेषः वर्तते। तत्र वार्तिकं वर्तते। प्राण्यङ्गादेव इति अग्रे वार्तिकं पठ्यते। एवं खलु? नाम प्राण्यङ्गादेव भवति। नाम प्राणिनि अपि यः तिष्ठति अथवा यत् तिष्ठति तद् अङ्गं स्यात्, प्राणिनः अङ्गं स्यात्। प्राणिनि तादृशमपि किञ्चित् तिष्ठति यस्य अङ्गत्वं न भवति। यथा मनः, मेधा, बुद्धिः, दया, करुणा
इत्यादयः अपि प्राणिषु भवन्ति, परन्तु तेषाम् अङ्गत्वं न भवति। अतः प्राण्यङ्गादेव इति वार्तिकमुच्यते। वार्तिकस्य कः अर्थः? उक्तः एव। अर्थात् प्राणिनि अपि अङ्गं भवेत्, तस्मादेव लच् विकल्पेन, अन्यथा लच् न भवत्येव, मधुवेव भवति। व्याख्याता कथयति भाष्ये तथा वचनादिति भावः। मूले उदाहृतं मेधावान्, मेधः अस्मिन् वर्तते अथवा अस्य वर्तते इति। यद्यपि मेधः प्राणिनि एव भवति, प्राणिस्थम् एव भवति, आकारान्तोऽपि वर्तते शब्दः, परन्तु अङ्गं नास्ति। मेधः इति अङ्गं न भवति। मेधः नाम बुद्धिः, अङ्गं न भवति। सः तु अदृश्यः गुणविशेषः तस्मिन् प्राणिनि भवति इति भावः। समीचीनम्। अतः मेधः इति शब्दात् मदपि सति मेधावान् इति अपि सिद्ध्यति इति भावः। समीचीनम्। अग्रे उच्यते, व्याख्याता तत्र कथयन् अस्ति, ननु इति कृत्वा, ननु लचश्चित्करणं व्यर्थम्। प्राणिस्थादातो लजन्यतरस्य तत्र लच् विहितः खलु। किमर्थं सः चित्कृतः? तत्र कथयति लचश्चित्करणं व्यर्थं। कुतः कथयति? चितः इति अन्तोदात्तत्वस्य प्रत्ययस्वरेण एव सिद्धेः। चितः इति एकं सूत्रमग्रे पठिष्यते अस्माभिः, तेन अन्तोदात्तत्वं क्रियते। अन्तोदात्तत्वं तु प्रत्ययस्वरेणैव सिद्ध्यति खलु। प्रत्ययः परश्च आद्युदात्तश्च, एवं खलु तत्र उच्यते। प्रत्ययः परतः भवति, आद्युदात्तत्वं प्रत्ययस्य कारणात् सिद्ध्यति, तेन अन्तोदात्तत्वं लभ्यते एव खलु। अतः चितः इत्यनेन अन्तोदात्तस्वरः भवतु, तदर्थम् अत्र लचः चित्करणं कर्तव्यम् इति नावश्यकं खलु। अतः आह इत्यतः कथयति किं प्रत्ययस्वरेणेति। मूले पश्यन्तु, प्रत्ययस्वरेण एव सिद्धे अन्तोदात्तत्वे चूडालः असि इत्यादौ स्वरितो वानुदात्ते पदादौ इति स्वरितबाधनार्थश्चकारः इति। नाम तत्र अग्रे स्वरसूत्रम् अस्माभिः पठिष्यते एकं, किं स्वरितः वानुदात्ते पदादौ एवं किल। तेन स्वरितत्वम् अत्र प्राप्तं भवति चूडालशब्दे। तत्स्वरितत्वम् अपि न भवेत् चूडाल इत्यत्र इत्येतदर्थं तत्र लचः चित्करणं कृतं। तस्मात् स्वरितो वानुदात्ते पदादौ इति अपि प्रबाध्य तत्र चितः इत्यनेन अन्तोदात्तस्वरः एव प्रवर्तताम्, तदर्थम् अत्र चित्करणं सार्थकं भवति। समीचीनम्। इत्येतदर्थं लच् इति चित्कृतः इति भावः। समीचीनम्। तदेव व्याख्याता अपि अत्र कथयन् अस्ति। अग्रे चूडालोऽसि इति कथयति। तत्र असि इत्येतद् तिङ्दिङः इति निहितम्। असि इति यत् क्रियापदं भवति तत् तिङ्दिङः इत्यनेन निहितं। निहितं नाम तत्र अनुदात्तत्वं तस्य विधीयते। अनुदात्तस्य नाम निघातः, निहितम् इति भावः। अग्रे कथयति चूडालात् सह ऋत्वे उत्वे, नाम चूडालशब्दात् सुप्रत्ययः भवति, तस्य स इति अवशिष्यते। तस्य सः अर्थात् तस्य सकारस्य, नाम सु इत्यनेन लब्धः यः सकारः ऋत्वे उत्वे, तस्य सुत्वेन अनुदात्तस्य आदुगुणस्य एकादेशः एकादेश उदात्तेन यत् तत्र एकादेश उदात्तेन
इति खलु उक्तं। तदेव स्वरितो वानुदात्ते पदादौ, परन्तु एकादेश उदात्तेन इति भिन्नं वचनम्। एकादेश उदात्तेन इति उदात्तत्वे तस्य परेण पूर्वरूपैकादेशे तस्य पदाद्यनुदात्तेन सह एकादेशत्वात् स्वरितो वानुदात्ते इत्यस्य प्राप्तौ तन्निवृत्त्यर्थं चित्करणमित्यर्थः। नाम कथम् अत्र नाम स्वरितत्वं कथं प्राप्तं भवति इति। यथा सन्धिकार्यं वर्तते तत्र खलु चूडालोऽसि इति। चूडाल स असि, चूडाल रु असि, चूडाल उ असि, तदनन्तरम् आदगुणः इत्यनेन एकादेशः भवति। शिवोर्चः इत्यत्र यतः कृतः चूडालोऽसि इति उच्यते। समीचीनं। पुनः पश्यन्तु कथयति तत्र असि इत्येतत् तिङदिङः इत्यनेन निहितं। तिङदिङः नाम एतेन अनुदात्तत्वं भवति असि इत्यत्र इत्यस्य। कथयति चूडालात् सह, नाम चूडालशब्दात् सुप्रत्यये ऋत्वे उत्वे तस्य सुत्वेन अनुदात्तस्य आदुगुणस्य, नाम तत्र आदुगुणः इत्यनेन ओत्वं क्रियते खलु, ओ इति। सः च एकादेशः वर्तते। सः एकादेशः यदि परादिवद्भावमपि प्राप्नोति तदापि तस्य तत्र अनुदात्तत्वं भवति खलु इति। तिङदिङः इत्यनेन अनुदात्तत्वम् असि इत्यत्र वर्तते इति उक्तं खलु। असि इत्यस्य अकारः परतः अस्त्येव। ततः कथयति एकादेश उदात्तेन इति उदात्तत्वे, तर्हि तत्र एकादेश उदात्तेन इति एकादेश उदात्तेन उदात्तः इति सूत्रं तत्र प्राप्नुयात्। अष्टमाध्याये एव इदं सूत्रं पठितं भवति। तस्य सूत्रस्य अर्थः भवति उदात्तेन सह अनुदात्तस्य यः एकादेशः सः उदात्तः भवति। उदात्तेन सह यः एकादेशः भवति सः अपि उदात्तः भवति इति। तर्हि प्रकृते यः विद्यमानः एकादेशः अस्ति ओ, तस्यापि उदात्तत्वं स्यात्। कथयति उदात्तत्वे तस्य परेण पूर्वरूपैकादेशे, पूर्वरूपमेकादेशः भवति परतः विद्यमानेन सूत्रेण केन एङ्गः पदान्तादति शिवोर्चः इत्यत्र यथा चूडालोऽसि इत्यत्र इत्यर्थः एकादेशे तस्य पदाद्यनुदात्तेन एकादेशः यः वर्तते सः पदाद्यनुदात्तत्वं प्राप्नोति। पदाद्यनुदात्तेन सह एकादेशत्वात्, पदाद्यनुदात्तः कः, असि इत्यत्र विद्यमानः अकारः, एकादेशत्वात् स्वरितो वानुदात्ते इत्यस्य, एवं खलु। तत्र स्वरितो वानुदात्ते इत्यस्य प्राप्तौ, नाम तेन विकल्पेन तत्र स्वरितत्वं प्राप्तं भवति इति भावः। मूले उक्तं खलु स्वरितो वानुदात्ते पदादौ इत्यस्य प्राप्तौ निवृत्त्यर्थं चित्करणम् इत्यर्थः। तस्यापि निवृत्तिः भवतु इति एतदर्थम् अत्र चित्करणं कृतं। चित्करणसामर्थ्यात् तु अत्र अन्तोदात्तत्वमेव भवति इति भावः। विशेषेण एते विषयाः स्वरप्रकरणे स्वराणां ज्ञानानन्तरं स्फुटाः भवन्ति। तथापि यावत् शक्यम् अत्र अस्माभिः अवगन्तुं शक्यं। तानि सूत्राणि तेषां स्वरप्रकरणे विद्यमानानां सूत्राणां सामान्येनापि यदि अर्थः बुद्धौ स्थाप्येत तर्हि समीचीनम् इति एतावान् विशेषः अत्र भवति। अस्मिन् सूत्रे भवति प्राणिस्थादातो लजन्यतरस्याम् इत्यत्र भवति। इदानीम् अग्रिमं सूत्रं वयं प्रविशामः। अग्रिमं च सूत्रं भवति एवं सिद्ध्मादिभ्यश्च इति। तत्र सूत्रे द्वे पदे स्तः सिद्ध्मादिभ्यः, पञ्चम्यन्तम् इदं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र
सिद्ध्म आदिः येषां ते सिद्ध्मादयः तेभ्यः सिद्ध्मादिभ्यः एवम् अत्र बहुव्रीहिणा विग्रहः कर्तव्यः। अत्र प्राणिस्थादातो लजन्यतरस्याम् इत्यस्मात् सूत्रात् लच् अन्यतरस्याम् इति पदद्वयम् अनुवर्तते। तदस्यास्त्यस्मिन् इति मतुप् इत्यत्र मतुवर्जितं तदस्यास्त्यस्मिन् इति सूत्रम् अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा तद्धिताः इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। व्याख्याता कथयति लज्वा स्यादिति यतः शेषपूर्णेन सूत्रार्थः व्याख्यातः वर्तते, उक्तः वर्तते। किमुक्तं मूले लज्वा स्यात् केभ्यः सिद्ध्मादिगणे पठितेभ्यः शब्देभ्यः। कस्मिन् अर्थे तत्र व्याख्याता कथयति मत्वर्थे इति शेषः, मत्वर्थे लच् इति प्रत्ययो भवति इति भावः। समीचीनं। तर्हि तत्र उदाहरणेषु प्रवेशात् पूर्वं वयं सिद्ध्मादिगणम् एकवारं पठामः। अत्र शब्दाः एवं वर्तन्ते, कानिचन गणसूत्राणि अपि वर्तन्ते। अस्तु। सिद्ध्म गडु मणि नाभि बीज वीणा कृष्ण निष्वाप पांसु पार्श्व परशु हनु सक्त मास मांस पार्णिधनमन्योः दीर्घश्च इति एकं गणसूत्रं वर्तते। तदनन्तरं वातदन्तबलललाटानामुञ्च इति अन्यत् सूत्रं वर्तते। जटाघटाकालाः क्षेपे इति अन्यच्च गणसूत्रमेकं वर्तते। तदनन्तरं पुनः केचन शब्दाः पठिताः पर्ण उदक प्रज्ञा सक्थ कर्ण स्नेह शीत श्याम पिङ्ग पित्त पुष्क पृथु मृदु मंड पत्र चटु कपि गंडु ग्रंथि श्री कुश धारा वर्ष्मन् पक्ष्मन् श्लेष्मन् पेश निष्वाप कुंड एते शब्दाः पठिताः। पुनः अन्ते एकं गणसूत्रम् अत्र दृश्यते क्षुद्रजन्तूपतापयोश्च इति। समीचीनम्। अयं सिद्ध्मादिगणः भवति। तत्र व्याख्याता कथयति अन्यतरस्याम् इति। सः अग्रिमः विचारः। ततः पूर्वम् उदाहरणं पश्यामः। सिद्ध्मलः इति सिद्ध्मवान् इति एतद् उदाहरणद्वयं साधितं वर्तते। समीचीनम्। सिद्ध्म इति कण्डूतिविशेषः कश्चन भवति, अथवा कुष्ठरोगस्य नाम विशेषः भवति। सिद्ध्म अस्मिन् वर्तते अथवा अस्य वर्तते इति सिद्ध्मलः। सिद्ध्मन् इति मूलशब्दः अत्र नकारान्तः भवति। लचि सति नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। सिद्ध्मल सुप्रत्ययः सस्य ऋत्वविसर्गे सति सिद्ध्मलः इति प्रयोगः सिद्धः भवति। समीचीनं। ततः यस्मिन् पक्षे लच् न भवति तत्र मतुब् भवति। मतुपि सति सिद्ध्मवान् इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। ततः कथयति अन्यतरस्याम् इति। मूले पश्यन्तु। अन्यतरस्यां ग्रहणं मतुप् समुच्चयार्थम् इति, न तु प्रत्ययविकल्पार्थं। नाम अत्र प्राणिस्थादातो लजन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इत्यपि अनुवर्तते इत्युक्तं खलु। तस्य ग्रहणमत्र कुतः? कथयति मतुप् समुच्चयार्थं। मतुपः अपि समुच्चयः नाम मतुप् अपि अत्र भवतु इति एतदर्थं, न तु प्रत्ययविकल्पार्थं।
समीचीनं। नाम लजेव विकल्पेन भवति इति न, परन्तु मतुप् अपि भवेत् इति एतदर्थम् अत्र अन्यतरस्याम् इति गृहीतम् इति भावः। कथयति अग्रे व्याख्याता अत्र स्पष्टीकरणं कुर्वन् अस्ति। कथयति पूर्वसूत्रात् अन्यतरस्याम् इत्यनुवर्तनं न लच् प्रत्ययविकल्पार्थं, किन्तु मतुप् प्रत्ययसमुच्चयार्थकमेव, नाम मतुप् प्रत्ययोऽपि भवतु एतदर्थमेव अन्यतरस्याम् इति अन्यतरस्याम् इत्यस्य अव्ययत्वेन अनेकार्थकत्वात्, नाम अन्यतरस्याम् इति अव्ययं यद् वर्तते तद् विकल्पार्थे एव न समुच्चयार्थे अपि प्रयुज्यते, तस्य अनेकः अर्थः वर्तते। अतः कथयति ततश्च सिद्मादिभ्यः लच् मतुप् च सिद्ध्यति इति लभ्यते। लजपि भवति मतुबपि भवति इति भावः, प्रयोगद्वयमपि भवति। एवं खलु। कथयति न च अन्यतरस्याम् इत्यस्य अत्र लच् प्रत्ययविकल्पार्थकत्वेऽपि तदभावे मतुप् सिद्धः इति वाच्यम्। एवं खलु। अन्यतरस्याम् इति विकल्पार्थकं यदि स्वीकृतं तर्हि तर्हि अपि पक्षे मतुप् सिद्धः एव भवति खलु। किमर्थम् एतादृशं व्याख्यानम् अत्र कर्तव्यम्। एवं खलु। कथयति लजभावे मतुबेव भवति इति, नाम लचः अभावे मतुबेव भवति, न तु अत इनिठनौ इति एतदर्थं समुच्चयविधानात् इति। नाम यस्मिन् पक्षे लच् न स्यात् तस्मिन् पक्षे मतुबेव भवेत्, इनि अपि च ठन् इति न भवेत्। अतः मतुप् तु भवत्येव, मतुबर्थे ये अन्यप्रत्ययाः भवेयुः तेऽपि पक्षे भवेयुः इति। नैव अस्तु सम्यक् अत इनिठनौ इति न भवतः। नाम अत्र अन्यतरस्यां ग्रहणम् एतदर्थं लजभावे मतुबेव भवतु इति। मतुबर्थे अन्ये ये विहिताः सन्ति इनिठनादयः ते न भवन्तु। सत्यं, ते न भवन्तु, एतदर्थम् अन्यतरस्याम् इति गृहीतं वर्तते इति भावः। तदाह तेनेति मूले पश्यन्तु, तेन अकारान्तेभ्यः इनिठनौ न। कथयति सिद्धादिषु ये अकारान्ताः वर्तन्ते, नाम अस्मिन् गणे ये अकारान्ताः बहवः पठिताः खलु अस्माभिः, प्रायशः अकारान्तः एव अधिकाः पठिताः। कथयति तेभ्यः इनिठनौ नेत्यर्थः, तेभ्यः इनिठनौ न भवतः। कथयति एतत् सर्वं भाष्ये स्पष्टम्, इदं सर्वमपि भाष्ये तत्र व्याख्यातं वर्तते, एषा युक्तिः भाष्ये उक्ता वर्तते इति भावः। सम्यक्। अग्रे कथयति सिद्म गडु मणि विजय पांसु हनु पार्ष्णि इत्यादयः सिद्मादिषु पठिताः, परन्तु गणपाठभेदेन तत्र अन्येपि बहवः शब्दाः दृश्यन्ते। गणपाठे अपि पाठान्तराणि अपि यदा वयं पश्यामः, यथा मया पुस्तकान्तरात् गणपाठः यः दृष्टः, तत्र तु एतावन्तेव शब्दाः न, तत्र तु अन्येपि शब्दाः वर्तन्ते इति भावः। अग्रे कथयति एवञ्च लज्वा स्यादिति विवरणवाक्ये वा शब्दश्च अर्थे इति विवरणवाक्ये वा शब्दश्चार्थे एवमेव लज्वा स्यात् इत्यत्र वा इति यदुक्तं सः वा इति चार्थे भवति। चार्थश्च समुच्चयः अत्र गृह्यते। चत्वारः अर्थाः अस्माभिः चार्थे द्वन्द्वे इत्यत्र पठिताः किल। अतः अत्र वा विवरणवाक्ये वा शब्दः चार्थे प्रयुक्तः अस्ति, स च अर्थः अन्यतरस्याम् इत्यस्मात् लब्धः वर्तते इति तत्र अस्माभिः तत्र स्पष्टीकरणमिदम् अत्र उच्यमानं वर्तते। अग्रे कथयति इदमन्यतरस्यां ग्रहणं, नाम अन्यतरस्याम् इत्यस्य पदस्य ग्रहणम् उत्तरसूत्रेषु सर्वत्र मत्वर्थीयविधिषु अनुवर्तते। उत्तरसूत्रेषु मत्वर्थीयविधिषु, नाम मत्वर्थे ये विधयः कृताः वर्तन्ते तेषु सर्वत्र अनुवर्तते, न तु रूढशब्देषु तु नानुवर्तते। अतो न तेषु मतुप् समुच्चयः इति आस्तां तावत्, तत्र मतुपः समुच्चयः न भवति इति एतावता व्याख्यानेन अत्र पर्याप्तं। सम्यक्।
गणसूत्रमत्र एकं वर्तते, तद् अस्माभिः अग्रिमपाठे द्रक्ष्यते। अद्यतनपाठे तावत् अत्रैव एतावदेव अस्माभिः विचार्यते। मङ्गलं। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्य तद्धितेषु मत्वर्थीयप्रकरणस्यास्य अस्माकं क्रमे 10मः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।